सभाये नमः, श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। कुप्पुस्वामी शास्त्री रिसर्च इंस्टिट्यूट संस्थापक्षतः प्रचाल्यमाने अस्मिन् सदसि ममापि भागः लब्धः इति भाग्यमिदं ममेति अहं भावयामि। सत्रस्यास्य अध्यक्षभूताः डॉक्टर चिर्रावूरी श्रीराम शर्मा महाशयाः, माम अधिकृत्य बहु उक्तवन्तः, तत्र सत्यमपि अस्ति असत्यमपि अस्ति उभयमस्ति। तत्र प्रातस्मरणीयानां ब्रह्मश्रीयुतानां गोड़ा सुब्रह्मण्यशास्त्री महोदयानां निकटे अहम् अधीतवान्, तेषां कृपया अधीतवान् इति तु सत्यं, कियल्लब्धमिति तु वक्तुं न शक्नोमि। तेषां कृपया किञ्चिदिव मया स्वीकृतमिति अहं भावयामि। तेषां कार्तज्ञं प्रकटयामि अस्माकं गुरूणां स्मरणं तैः कृतं मया च कारितम् इति। सदसि समुपस्थिताः महान्तः बहवः सन्ति, कृष्णमूर्तिशास्त्री महाशयाः, मणिद्रावणशास्त्रिणः, स्वामीनाथमहाशयाः, एवम् अन्ये लक्ष्मीनाथताताचार्यमहाशयाः बहवः सन्ति। सर्वेषामपि एवं कृष्णकान्तशर्माणः सर्वेषामपि प्रथमतः एवं वेदिकायाम् उपस्थिताः ये पाण्डुरङ्गी महाशयाः, सोदर्यः उज्ज्वलाझा महाशयाः, एवं सर्वेषामपि प्रथमतः नमस्कारान् समर्पयामि। तत्र स्वामिपादानां भाषणं श्रुतम् अस्माभिः सर्वैः, तेषां भाषणश्रवणेन अनेके सन्देहाः अनेकाः समस्याः मनसि आगच्छन्ति। कथं वा, यतः न्यायदर्शनं अथवा न्यायदर्शनसम्बद्धं वैशेषिकदर्शनं न केवलं मुक्तिबोधकमेव नास्ति, पदार्थविज्ञानप्रदर्शनपरमस्ति। तत्र तेषाम् एवं वैभवं सृष्टौ ये पदार्थाः ते सर्वेपि परिगणिताः, कथं वा सृष्टिः जायते इति तत्र साङ्ख्यानां पद्धतिरन्या न्यायवैशेषिकदर्शने पद्धतिरन्या कथं वा सृष्टिः इति। तत्र जीवनिरूपणावसरे तैः उद्भावितं मुक्तात्मनि कीदृशी पद्धतिः इति, तत्र आत्मनसंयोगस्य अभावात् ज्ञानं नोत्पद्यते इति एवं रीत्या विचारः कृतः। तत्र बहु चिन्तनीयमस्ति, ज्ञानवत्वम् आत्मनः लक्षणं, तत्र जीवेश्वरसाधारणम् अस्माभिरुच्यते, समवायसम्बन्धेन ज्ञानवत्वं वक्तव्यम्। द्रव्यं तत् गुणवत्वेन भाव्यम्, परन्तु ईदृशी स्थितिः शास्त्रे वर्तते
उत्पन्न द्रव्यम क्षणमगुणम निष्क्रियं च तिष्ठति इति। तत्र अहम भावयामि गुणवत्व योग्यता इति केनचित् प्रकारेण तत्र अवश्यं वक्तव्यम्, अन्यथा द्रव्यमेव न भवेत् इति बहु चिन्तनीयमस्ति तत्र तस्मिन् विषये। चिन्तनार्थम् अवसरो दत्तः इति स्वामिपादानां कार्तज्ञं प्रकटयामि। तत्र जीवस्वरूपं जीवः कीदृशः इति प्रथमतः सत्रस्यास्य सम्पूर्णसत्रस्य विषयः प्रथमः प्रश्नः जीवः कीदृशः इति। कथम् अयं प्रश्नः उदेति इति प्रथमतः आलोचनीयं। वयं सर्वे जीवाः, जीवः कीदृशः इति कथं वा प्रश्नः इति। वयं सर्वे जीवाः प्रत्यक्षतः दृश्यन्ते, अहं जीवः भवान् जीवः इति। तत्रैव विचारः अस्ति, ये परिदृश्यमानाः, यत् दृश्यमानं वर्तते तदेव जीवस्वरूपं वा, अहोऽस्मि तद्भिन्नतया किञ्चित् जीवस्वरूपं वर्तते वा इति तत्रैव शास्त्रविचारः प्रवर्तते। तत्र परिदृश्यमानमेव जीवस्वरूपम् इति वदन्तः शास्त्रज्ञाः केचन आसन्। नहि नहि, परिदृश्यमानम् इदं जीवस्वरूपं भवितुं नार्हति, तत्र बहवः दोषाः भवन्ति, अतः अपरिदृश्यमानं किञ्चित् जीवस्वरूपं वक्तव्यमिति तत्र अत एव शास्त्रेषु अयं विचारः प्रवृत्तः आसीत्। तत्र न्यायदर्शने अथवा वैशेषिकदर्शने जीवस्वरूपमित्युक्तौ तत्र सिद्धान्तमुक्तावल्यां यदुक्तं तदेव प्रथमतः बुद्धौ आयाति, आत्मेन्द्रियाद्यधिष्ठाता करणं हि सकर्तृकम् इति। आत्मा इन्द्रियादीनाम् अधिष्ठाता, करणं हि सकर्तृकं करणं भवति इति। एतानि इन्द्रियादीनि अथवा शरीरं करणभूतं, करणञ्च कर्तृविशिष्टत्वेन भाव्यं, यथा वास्यादिः इति। तत्र वास्यादिकरणं छेदने स्वतन्त्रतया समर्थं न भवति, अतः तत्र केनचित् कर्त्रा भाव्यम्। एवमेव इन्द्रियम्, इन्द्रियादि वा अथवा शरीरं वा कर्त्रधिष्ठितं करणत्वात् वास्यादिवतु इत्यनुमानेन तत्र केनचित् कर्त्रा भाव्यं। सः कर्ता कः, सः अधिष्ठाता कः इति प्रश्ने एतत् परिदृश्यमानशरीराद्यपेक्षया इन्द्रियाद्यपेक्षया भिन्नः कश्चन कर्ता अस्ति, स एव जीवः, स एव जीवात्मा इति। तत्र शास्त्रे बहुषु ग्रन्थेषु, न्यायदर्शने, वैशेषिक वा, आत्मविचारः आत्मविचारः इत्यस्ति, जीवविचारः इत्येव मन्तव्यम्। तत्र ईश्वरविचारः बहु अस्ति, अत्र तु ग्रन्थपरिशीलनेन अयं विचारः जीवात्मसम्बद्धः अयं विचारः इति मन्तव्यम्। तत्र जीवः कीदृशः इति विचारे केचन ग्रन्थाः परिशीलनीयाः इति मम मतिः। तत्र न्यायदर्शने किमुक्तं संक्षेपेण, एवं वैशेषिकदर्शने किमुक्तं, महान् भेदः नास्ति न्यायवैशेषिकयोः, परन्तु कथनरीतावेव भेदः अस्ति। किमुक्तम्, एवं कथं वा अन्यानि शास्त्राणि विवदन्ते अस्मिन् विषये इति केचन अंशाः इदानीं मया प्रस्तूयन्ते।
तत्र प्रथमतः न्यायदर्शने गौतम महर्षिणा इदं सूत्रम् आरचितं प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांतावयव तर्क निर्णयवाद जल्प वितंडा हेत्वाभास छलजाति निग्रहस्थानानां तत्वज्ञानात् निःश्रेयसाधिगमः इति षोडश पदार्थाः प्रमाण प्रमेयादयः द्वितीयः पदार्थः प्रमेयात्मकः प्रमेयञ्च द्वादशविधमिति तत्र प्रमेयत्वम् इत्युक्तौ प्रभाविषयत्वं पारिभाषिकमिति मन्तव्यम् अन्यथा सर्वेषामपि प्रमेयत्वं वर्तते प्रमाणादीनामपि प्रमेयत्वं वर्तते एवं पारिभाषिकमिति मन्तव्यम् इदं प्रमेयम् इति यत् स्वरूपम् उच्यते न्यायसूत्रे द्वितीयपदार्थतया तत्र प्रमेयं द्वादशविधमिति आत्म शरीरेन्द्रियार्थ बुद्धि मनः प्रवृत्ति दोष प्रेत्यभाव फल दुःखापवर्गास्तु प्रमेयम् इति तत्र न्यायभाष्ये एतत् सूत्रव्याख्यानावसरे एवमुक्तं तत्र आत्मा सर्वस्य द्रष्टा सर्वस्य भोक्ता सर्वज्ञः सर्वानुभावी इति अपि च एवमुक्तं न्यायभाष्ये वात्स्यायनेन तत्र आत्मा तावत् प्रत्यक्षतः न गृह्यते सः आप्तोपदेशमात्रादेव न गृह्यते किन्तु अनुमानाच्च प्रतिपत्तव्यः भवति अयमात्मा तत्र हेतूपपादकं सूत्रम् इच्छा द्वेष प्रयत्न सुख दुःख ज्ञानान्यात्मनो लिङ्गम् इति इच्छादयः लिङ्गम् इति आत्मनः अत्र पुनः एवं भाष्यं वर्तते यज्जातीयस्य अर्थस्य सन्निकर्षात् सुखम् आत्मा उपलब्धवान् तज्जातीयमेव अर्थं पश्यन् उपादातुमिच्छति सेयम् आदातुमिच्छा एकस्य अनेकार्थदर्शिनः दर्शनप्रतिसन्धानात् भवति लिङ्गम् आत्मनः इति वस्तुतः अस्य वाक्यस्य यज्जातीयस्य अर्थस्य सन्निकर्षात् इत्यादि वाक्यस्य विवरणं तत्र न्यायवार्तिकेपि नास्ति न्यायवार्तिकतात्पर्यटीकायामस्ति तत्र प्रथमतः न्यायवार्तिकतात्पर्यटीकापर्यन्तं गमनात् प्राक् न्यायवार्तिकं किञ्चित् परिशीलयामः न्यायवार्तिके समानासमानजातीयविशेषणार्थं सूत्रम् इदं वाक्यम् आदौ अवतारिकारूपेणापि इत्यपि वक्तुं शक्यते इच्छाद्वेषप्रयत्ने इच्छाद्वेषप्रयत्नसुखदुःखज्ञानान्यात्मनोलिङ्गम् इति सूत्रस्य अवतारिकारूपेण समानासमानजातीयविशेषणार्थं सूत्रमिति तत्र समानपदार्थाः इत्युक्तौ इदानीं आत्मनः लिङ्गमुच्यते आत्मना समानजातीयपदार्थाः इत्युक्तौ किं भवति तत्र शरीरादयः भवन्ति एवम् असमानजातीयपदार्थाः इत्युक्तौ प्रमाणादिपदार्थाः इति भाव्यं समानासमानजातीयविशेषणार्थम् इति न्यायवार्तिके वर्तते विशेषणार्थम् इत्युक्तौ मया स्वीकृतं विसिनष्टीति विशेषणमिति तत्र भेदार्थं तत्र नोल्लिखितं परन्तु एवं गृहीतं समानजातीयेभ्यः असमानजातीयेभ्यश्च विशेषणार्थं नाम भेदप्रतिपादनार्थम् इदं सूत्रमिति न्यायवार्तिके उक्तम् अपि च न्यायवार्तिके किमुक्तं तत्र इच्छादीनां प्रतिसन्धानम् आत्मास्तित्वप्रतिपादकं कथम् इच्छादि अनुपलभ्यमानम् आत्मानं गमयति समाधानं स्मृत्या सह एकविषयभावात् इति समाधानं यस्मादेव इच्छादयः स्मृत्या सह एकविषया भवन्ति तस्मात् एककर्तृकत्वं प्रतिपादयन्ति नहि नानाकर्तृकाणां नानाविषयाणां नानानिमित्तानाञ्च प्रतिसन्धानमस्ति यथा इच्छादयः प्रतिसन्धीयन्ते तथा नहि रूपरसगन्धस्पर्शप्रत्ययाः प्रतिसन्धीयन्ते नहि
यद्रूपम अद्राक्षम सोयम स्पर्श इति नास्ति नापि देवदत्त दृष्टे यज्ञदत्त प्रतिसंधानं दृष्टम नहि भवति देवदत्तो यमद्राक्षीत यज्ञदत्तः तमद्राक्षम इति नहि अस्ति किं कारणम् इति चेत् बुद्धि भेदानां प्रतिनियत विषयत्वात् इति प्रतिनियत विषयाः इतरेतर व्यावृत्ति रूपाः नैरात्म्यवादिनो न भवन्तीति नयुक्तं प्रतिसंधानं तस्मात् यहा प्रतिसंधाता सहा आत्मा इति वाचस्पति मिश्रैः तात्पर्य टीकायां एवमुक्तं तत्र प्रागेव मया उक्तं न्यायभाष्ये यज्जातीयस्य अर्थस्य सन्निकर्षात् सुखमात्मा लब्धवान् इत्यत्र यज्जातीयस्येति व्याप्तिस्मृति कथनम् तज्जातीयमेव अर्थं पश्यन् इति अस्ति किल तज्जातीयं पश्यन् इति पक्षधर्मोपनयः पक्षधर्मता तत्र व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः परामर्शादेव अनुमितिः अतः उभयोः मेलनम् उभयोः अत्र सम्भवः न्यायभाष्ये उक्तः इति तत्र वाचस्पतिमिश्रैः उक्तं तस्मात् अयं सुखहेतुः इत्यनुमाय आदातुमिच्छति सेयमिच्छा कीदृशी सेयमिच्छा ईदृशी व्याप्तिग्रहण तत्स्मरण पक्षधर्मताग्रहण अनुमान इच्छादीनां एककर्तृकत्वं सूचयति एतादृशी इच्छा भेदे प्रतिसंधानाभावेन तदनुपपत्तेः इति कर्तॄणां भेदः तर्हि प्रतिसंधानं कथं वा युक्तं स्यात् इति यश्चासौ एकः अनुभविता च स्मर्ता च अनुमाता च ईशिता च सः आत्मा न च शरीरमेव शरीरम् एवं भवितुमर्हति तस्य बाल्यकौमारयौवनवार्धकभेदेन अन्यत्वात् नेन्द्रियं नेन्द्रियम् आत्मा इन्द्रियान्तरगृहीते इन्द्रियान्तरेण अप्रतिसन्धानप्रसङ्गात् यमहम् अद्राक्षं तं स्पृशामि इति नैव स्यात् यदि इन्द्रियम् आत्मा स्यात् नापि मनः आत्मा तस्य करणत्वेनैव अनुमानात् इति इदं सर्वं तात्पर्यटीकायां नाम किमर्थं मया उक्तम् एतत् सर्वमेव भङ्ग्यन्तरेण इदानीन्तनग्रन्थेषु निरूपितमिति अस्माभिः भावनीयं वैशेषिकदर्शने आत्मलिङ्गतया इदं सूत्रम् आरचितं प्राणापान निमेषोन्मेष जीवन मनोगतीन्द्रियान्तरविकाराः सुखदुःखेच्छा द्वेषप्रयत्नाश्चात्मनोलिङ्गानि इति आत्मनः एतानि सर्वाणि लिङ्गानि इति नाम केवलम् आत्मनः लिङ्गं ज्ञानमेवेति नैव मन्तव्यं केवलं ज्ञानमेव नास्ति प्राणादयोऽपि सन्ति आत्मनो लिङ्गानि तथा हि तत्र उपस्कारे एवमस्ति शरीरान्तश्चारिणि समीरणे प्राणापानत्वलक्षणे प्रयत्नं विना अनुपपद्यमाने यस्य प्रयत्नात् भवतः सः नूनमात्मा इति इति प्राणापानयोः लिङ्गत्वम् आत्मनि एवं निमेषोन्मेषावपि द्वितीयं द्वितीयं लिङ्गमिदं शरीरस्य अधिष्ठातारमनुमापयतः तथा हि निमेषस्तावत् अक्षिपक्ष्मणोः संयोगजनकं कर्म उन्मेषः तयोरेव अक्षिपक्ष्मणोः विभागजनकं कर्म एते च कर्मणि नोदनाभिघातादिदृष्टकारणमन्तरेण
నిరంతరం ఉత్పద్యమాని ప్రయత్నం వినా నోత్పద్యేతే యథా దారుపుత్రక నర్తనం కస్యచిత్ ప్రయత్నాత్ దారుపుత్రక నర్తనం ఏ టాయ్ డాన్సెస్ వితౌట్ ద ఎఫర్ట్స్ ఆఫ్ ఎ పర్సన్ ఏవం అక్షి పక్ష్మ నర్తనమపి దారుపుత్ర నర్తనం యథా తథా తత్రాపి కేనచిత్ పురుషేణ భావ్యం ఏవం అక్షి పక్ష్మ నర్తనేపి కేనచిత్ కర్త్రాభావ్యం తేన ప్రయత్నవాన్ అనుమీయతే సచ ఆత్మ ఇది ద్వితీయం లింగం ఏవం జీవనమపి ఆత్మలింగం తృతీయం జీవనపదేన లక్షణయా అత్ర జీవన కార్యం వృద్ధి క్షత భగ్న సంరోహణాది లక్షయతి తథాచ యథా గృహపతిః భగ్నస్య గృహస్య నిర్మాణం కరోతి లఘీయో వా గృహం వర్ధయతి తథా దేహాధిష్ఠాత గృహస్థానీయస్య దేహస్య ఆహారాదినా వృద్ధిం ఉపచయం కరోతి క్షతంచ భేషజాదినా ప్రరోహయతి భగ్నంచ కరచరణాది సంరోహయతి తథా చ గృహపతిరేవ దేహస్యాప్యధిష్ఠాత సిద్ధ్యతి ఇదం తృతీయం లింగం ఏవం చతుర్థం మనోగతిరపి ఆత్మలింగం మనస్తావతు మూర్తం అణుచాయితి శాస్త్రేస్మినితః ప్రాగేవ ప్రతిపాదితం తథా చ అభిమత విషయగ్రాహిణి ఇంద్రియే విషయస్య నివేశనం కథం భవతి ఇంద్రియే విషయ సమర్పణం ఆవశ్యకం తదానీమేవ విషయస్య ప్రత్యక్షత భవతి ఇచ్ఛా ప్రణిధానాధీనం తథా చ యస్య ఇచ్ఛా ప్రణిధానే మనః ప్రేరయతః సః ఆత్మా యథా గృహ కోణావస్థితో దారకః కశ్చన బాలకః లాక్ష కందుకం లాక్షా గుటకం వా గృహాభ్యంతరే ఏవ ఇతస్తతః ప్రేరయతి అనంతరం ఇంద్రియాంతర వికారః ఖల్వపి దృశ్యతే హి నాగరంగస్య చిర బిల్వస్య వా రూప విశేష సహచరితం రస విశేషం అనుభూయ నాగరంగస్యా ఇత్యుక్తం తత్ర ఇట్స్ ఎ కైండ్ ఆఫ్ ఎ ఫ్రూట్ ఆరెంజ్ ఏవం అనదర్ కైండ్ ఆఫ్ ఎ ఫ్రూట్ చిరబిల్వా ఇది నాగరంగస్య చిరబిల్వస్య వా రూప విశేష సహచరితం రస విశేషం అనుభూయ ఏకం వారం ఖాదితవాన్ అనుభూయ పునః తాదృశం ఫలం ఉపలభమానస్య రసగర్ధి ప్రవర్తిత దంతోదక సంప్లవ ఫలదర్శనేన దంతయో అంతః కించిత్ జలమాగతం తెలుగు భాషాయాం నోరూరింది చుచ్యతే అస్మాభిః కించిత్ జలమాగతం కథమాగతం ఇది ఇదానీం ఫలం దృష్ట్వా కథం అంతః జలమాగతం సచ ఆమ్లరసానుమితిమంతరేణ నభవతి ఇది ప్రథమః ప్రథమం సోపానం అనుమితి వ్యాప్తిస్మృతిమంతరేణ నభవతి ద్వితీయం సోపానం అనంతరం వ్యాప్తిస్మృతిశ్చ సంస్కారం వినా న సంభవతి సంస్కారశ్చ వ్యాప్తి అనుభవమంతరేణ న సంభవతి వ్యాప్తి అనుభవశ్చ భూయోదర్శనమంతరేణ నభవతి ఏవం రీత్యా ఏయం జ్ఞానపరంపరా అస్తి సా నైకం కర్తారమంతరేణ కార్యకారణభూత సంభవతి సచైవ కర్త ఆత్మా ఏవం అంతిమం లింగం సుఖాదయశ్చ జ్ఞానవదేవ ఆత్మలింగాని ద్రష్టవ్యాః సుఖాదయః ఇతి ద్రష్టవ్యాః ఇత్యుక్తం తథా హి సుఖాదికం అనుమాన ప్రకారః సుఖాదికం క్వచిదాశ్రితం ద్రవ్యాశ్రితం వా సుఖాదికం పక్షీకృత్య ద్రవ్యాశ్రితత్వం సాధ్యతే కార్యవస్తుత్వాత్ గుణత్వాద్వా రూపాదివతు ఇతి ఇతర బాధ సహకృతం సామాన్యతో దృష్టమేవ అష్టద్రవ్యాతిరిక్త ద్రవ్యాశ్రితత్వం విషయీకరోతి
नहि पृथिव्यात् यष्टकानाश्रिता इच्छा द्रव्याश्रिता इति प्रतिज्ञा केयम् प्रतिज्ञा अस्ति पृथिव्यात् यष्टकानाश्रिता इयम् इच्छा किञ्चित् द्रव्याश्रिता इति इच्छा इति प्रतिज्ञा अस्ति सा च प्रतिज्ञा अष्टद्रव्यातिरिक्तद्रव्याश्रितत्वं प्रकारमनादाय न पर्यवस्यति तच्चातिरिक्तं द्रव्यं आत्मा ननु सिध्यतु आत्मा स्थिरः सतु नित्यः इति कुतः कुतश्च द्रव्यं इत्युक्तौ वैशेषिक सूत्रमेव तत्राप्य अस्ति तस्य द्रव्यत्व नित्यत्वे वायुना व्याख्याते इति अनंतरं सूत्रं यदा वायु परमाणोः अवयव कल्पनायां प्रमाणं नास्ति अतएव नित्यत्वं तथा आत्मनोपि इति यदा गुणवत्वाद् वायु परमाणुः द्रव्यं तथा आत्मापि इति तत्र इदं सूत्रं एवं अनन्तरं लक्षणमालायां उदयनाचार्यैः सह लघुग्रन्थः तत्रापि एवं लघु लक्षणमस्ति तत्र ज्ञानाद्यधिकरणमात्मा इदानीम् अस्माभिः यदुच्यते तल्लक्षणं तत्र ज्ञानाद्यधिकरणमात्मा इत्युक्त्वा तत्रैव ज्ञानेति गुणान्तराधिकरणानां पृथिव्यादीनां निरासः दलसार्थक्याने आदीति लक्षणान्तर लक्षणांतर सूचनम ज्ञानवत्वम इच्छावत्वम प्रयत्नवत्वम च जीवेश्वर साधारणतया अतः आदिपदम अधिकरणमिति ज्ञानस्य उदासः ज्ञानमेव आत्मा इति उक्तं चेत् असंभव ज्ञाने एव अतिव्याप्तिः एवं असंभवोपि भवति इति ज्ञान समवायि कारणमिति तु न कर्तव्यम् ईश्वराव्यापकत्वात् इति यतः नित्यज्ञानवत्वात् इति इति लक्षणमालायाम् उदयनाचार्यैः यदुक्तं तद् इदानीन्तर अस्माकं लक्षणमेव इति मन्तव्यम् इदानीं सिद्धान्तमुक्तावल्याम् आत्मेन्द्रियाद्यधिष्ठाता करणं हि सकर्तृकम् इत्युक्तं किल आत्मा जीवात्मा इन्द्रियाणां शरीरस्य च अधिष्ठाता भवति अधिष्ठाता इत्युक्तौ जनकताख्यपरम्परासम्बन्धेन इन्द्रियाणां ज्ञानवत्त्वसम्पादकः सम्पादकः यतः ज्ञानजनकत्वात् इन्द्रियाणां ज्ञानजनकत्वात् जनकतासम्बन्धेन ज्ञानवत्त्वं तत्र इन्द्रियेषु एवं अवच्छेदकताख्य परंपरा संबंधेन च शरीरस्य ज्ञानवत्व संपादकः कथम् इत्युक्तौ शरीरावच्छेदेन ज्ञानस्य जायमानत्वात् ज्ञानावच्छेदकत्वात् शरीरस्य तथा च इन्द्रियाध्यधिष्ठातृत्वं आत्मनो लक्षणम् अनुमानन्तु इन्द्रियाणि शरीरं च ज्ञात्रधिष्ठितं अचेतनत्वे सति जनकत्व अवच्छेदकत्व अन्यतर सम्बन्धेन ज्ञानवत्वात् इति वास्यादिवत् इति दृष्टान्तः यद्यप्यात्मनि अहं जाने अहं सुखी इत्यादि अहं शब्दप्रत्ययविषयत्वं प्रत्यक्षविषयत्वम् अस्ति एव तथापि विप्रतिपन्नं प्रति अर्थात् शरीरमेव आत्मा इत्यादिरीत्या वदन्तं चार्वाकादिं प्रति प्रथमत एव शरीरादिभिन्नः तत्प्रतीतिगोचरः इति प्रतिपादयितुं न शक्यते इत्यतः प्रमाणान्तरं दर्शितं करणं हि सकर्तृकम् इति वास्यादीनां छिदाकरणानां कर्तारमन्तरेण फलानुपधानं दृष्टम् एवं चक्षुरादीनां ज्ञानकरणानामपि फलोपधानं कर्तारमन्तरेण नोपपद्यते इति अतिरिक्तः कर्ता कल्प्यते स एव आत्मा आत्मस्वरूपविषये बहवः बहुधा विप्रतिपद्यन्ते तेषां मतानि सङ्ग्रहेण निरूप्य तत्र दोषः प्रदर्श्यते अन्ततः प्रथमतः चार्वाकमतं चार्वाकैः किमुच्यते अहं स्थूलः इत्यादि प्रतीतयः
स्थौल्याद्याश्रय देह सामानाधिकरण्येन प्रवर्तन्ते न आम अहमित्युक्तौ देहः इत्यर्थः देहश्च भूतचतुष्टय प्रकृतिकः यद्यपि पृथिव्यादि भूताना भूतानि अचेतनान्येव उपलभ्यन्ते तथापि तेषां संघाते चैतन्यं मदशक्तिवत् भवति न च तर्हि मृतशरीरेऽपि चैतन्यम् उपलभ्येत इति चेत् प्राणाभावेन ज्ञानाभावोपपत्तेः इति चार्वाकाणां मतम् चार्वाकाणां मतम् इदानीं तन्मतं न समीचीनम् इत्युच्यते योऽहं बाल्ये पितरावन्वभूवं सोऽहमिदानीं प्रणप्तॄन् अनुभवामि इति देहभेदेऽपि आत्मनः प्रतिसन्धीयमानत्वात् अवयवोपचयापचयादिना देहानां भिन्नत्वात् यदनुवृत्तं तद्व्यावृत्तेभ्यः भिन्नं यथा कुसुमेभ्यः सूत्रं भिन्नमिति अनुवृत्तस्य आत्मनः व्यावृत्तेभ्यः देहेभ्यः भेदस्य आवश्यकत्वात् द्वितीयं मतम् इन्द्रियाण्येव आत्मा इति आत्मा इत्युक्तौ जीवः इत्येव अर्थः तत्र अहं पश्यामि अहं जिघ्रामि इत्यादि प्रत्ययं प्रमाणयन्ति ते इन्द्रियात्मवादिनः तदयुक्तम् इन्द्रियाणां नाशे सति स्मृत्यनुपपत्तिप्रसङ्गात् योऽहमपश्यं सोऽहमिदानीम् अन्धो भूत्वा स्पृशामि इति अनुसन्धानानुपपत्तिः एवं मनसोपि आत्मत्वमयुक्तं मनसः अणुत्वात् अतीन्द्रियत्वात् ज्ञानादेस्तद्गुणत्वे अप्रत्यक्षत्वापत्तेः किञ्च चक्षुषा पश्यामि श्रोत्रेण शृणोमि मनसा ध्यायामि इत्यादिरीत्या इन्द्रियाणां मनसश्च करणत्वेनैव अनुभवात् कर्तृत्वेन अननुभवात् कर्तृकरणयोश्च भेदात् इन्द्रियादीनाम् आत्मत्वं कर्तृभूतम् आत्मत्वं नैव सम्भवति इति तृतीयं बौद्धाः बौद्धमतं ते किं वदन्ति क्षणिकविज्ञानमेव आत्मा इति वदन्ति सङ्ग्रहेण मया उच्यते क्षणिकत्वं नाम द्वितीयक्षणवृत्तिध्वंसप्रतियोगित्वं तच्च द्विविधं प्रवृत्तिविज्ञानम् आलयविज्ञानञ्च तत्र किं वदन्ति अयङ्घटः इति सविषयकं ज्ञानम् आलयविज्ञानं कदा वर्तते जाग्रदवस्थायाम् एवं स्वप्ने अहमित्याकारकम् आलयविज्ञानं निर्विषयकं विज्ञानं सुषुप्तौ वर्तते तच्च आलयविज्ञानं स्वतः प्रकाशरूपत्वात् चेतनं ज्ञानसुखादिकं तस्यैव आकारविशेषः तस्यापि भावत्वादेव क्षणिकत्वं पूर्वपूर्वविज्ञानस्य उत्तरोत्तरविज्ञाने हेतुत्वात् सुषुप्त्यवस्थायामपि आलयविज्ञानधारा निराबाधैव इति तेषां मतं परन्तु तन्मतं न समीचीनं विज्ञानस्य जगद्विषयकत्वं वा यत्किञ्चित् विषयकत्वं वा इति तत्र विचारः प्रवर्तते विकल्पः क्रियते इदानीं सिद्धान्तिना सर्वविषयकत्वे किं स्यात् सर्वेषां सर्वज्ञत्वापत्तिः यदि तद्विज्ञानं यत्किञ्चित् विषयकं स्यात् तर्हि विनिगमनाविरहः कीदृश विषयकत्वं तस्य विज्ञानस्य इति कथं वा वक्तुं शक्नुमः अपि च ज्ञानस्य सुषुप्तावपि विषयावभासप्रसङ्गाच्च यतः विज्ञानं वर्तते किञ्चित् विषयकं विज्ञानं वर्तते सविषयकं विज्ञानं वर्तते अतः विषयावभासप्रसङ्गः सुषुप्तौ न च सुषुप्तौ निराकाराच्चित्सन्ततिः अनुवर्तते इति नैव वाच्यं तस्याः चित्सन्ततेः स्वप्रकाशत्वे प्रमाणाभावात् अन्यथा घटादीनामपि ज्ञानत्वापत्तिः इष्टापत्तिः यतः बौद्धमते विज्ञानव्यतिरिक्तं वस्तु नास्ति इत्युक्तौ तथा वक्तुं नैव शक्यते घटादेः अनुभूयमानस्य अपलपितुम् अशक्यत्वात् इति एवं बहवः दोषाः बौद्धानाम् उपरि वर्तन्ते बौद्धमतं नैव स्वीकर्तव्यम् इति अनन्तरं वेदान्तिमतं यद्यपि नित्यविज्ञानमेव आत्मा इत्यङ्गीक्रियते बहवः दोषाः बौद्धापेक्षया अत्र न सन्ति नित्यविज्ञानम् इत्युक्तत्वात् ते च एवं प्रमाणयन्ति अविनाशीवारेयमात्मा सत्यज्ञानमनन्तं ब्रह्म इत्यादि श्रुतेः इति परन्तु तदपि मतं नैव युक्तिसहम् इति
एतादृश विज्ञानस्य निर्विषयकत्वे ज्ञानत्वानुपपत्तिः सविषयकत्वे तादृश विज्ञानस्य किञ्चित् विषयकत्वे विनिगमनाग्रहः सर्वविषयकत्वे अस्माकमपि सर्वज्ञत्वापत्तिः किञ्च अहं जानामि इत्यादिना आत्मनः ज्ञानाश्रयत्वेनैव प्रतीतेः ज्ञानस्वरूपत्वा अनुपपत्तेः आत्मस्वरूप ज्ञानातिरिक्तम् आत्मैव ज्ञानं किल चैतन्यं किल तदतिरिक्तं वृत्तिज्ञानमस्ति इति तदुक्तिः नैव शोभते तत्सत्त्वे मानाभावात् इति नैयायिका वदन्ति आत्मनः सविषयकत्वस्यापि अननुभवात् ज्ञानरूपत्वे सविषयकत्वं स्यात् आत्मनः सविषयकत्वं नानुभूयते अतः ज्ञान भिन्नः नित्यः आत्मा इति सिद्धं सत्यं ज्ञानमिति तु ब्रह्मपरं जीवे तु नोपयुज्यते ज्ञानाज्ञानसुखित्वादिभिः जीवानां भेदसिद्धौ सुतरामीश्वरभेदः अन्यथा बन्धमोक्षव्यवस्था अनुपपत्तेः येऽपि योऽपि ईश्वराभेदबोधकः वेदः सोऽपि तदभेदेन तदीयत्वं प्रतिपादयन् स्तौति अर्थवादः अभेदभावन एव यतितव्यमिति वदन्ति अत एव सर्वे एव आत्मनि समर्पिताः इति तत्र सर्व एव आत्मनि समर्पिताः इत्यपि श्रूयते अनन्तरं साङ्ख्यमतं प्रकृतिः कर्त्री पुरुषस्तु पुष्करपलासवन्निर्लेपः किन्तु चेतनः इति तेषां मतम् एवमस्ति नाम चैतन्यम् एकत्र कर्तृत्वम् अपरत्र इति तेषां मतं बहु अस्ति प्रधानविषयस्तु अत्र इदमपि मतं न समीचीनं कृत्यदृष्टभोगानामिव चैतन्यस्यापि सामानाधिकरण्यप्रतीतेः यत्र चैतन्यं यत्र कर्तृत्वं तत्रैव चैतन्यं वक्तव्यं कुत्रचित् चैतन्यं कुत्रचित् कर्तृत्वम् इति कथं वा वक्तुं प्रभवन्ति भवन्तः इति तद् कर्तृभिन्ने चेतने प्रमाणं नास्ति चेतनोऽहं करोमि इति प्रतीतिः चैतन्यांशे भ्रमः इति कथं वा भवन्तः वक्तुं प्रभवन्ति तदा सति कृत्यंशेऽपि तथा वक्तुं शक्यते किञ्च बुद्धेः नित्यत्वे मोक्षाभावप्रसङ्गः अनित्यत्वे तत्पूर्वम् असंसारापत्तिः न च बुद्धेः प्रकृतिकार्यत्वेन अचैतन्यं कार्यकारणयोः तादात्म्यादिति वाच्यं कार्यकारणयोः तादात्म्यस्य असिद्धेः कर्तुः जन्यत्वे मानाभावात् वीतरागजन्मादर्शनात् अनादित्वं कर्तुः अनादिभावस्य नाशासम्भवात् नित्यत्वम् अतः प्रकृत्यादिकल्पनेन आवश्यकता नास्ति इति तेषां मतं निराकृतम् अतः अन्ततः न्यायवैशेषिकमतरीत्या ज्ञानाश्रयत्वेन प्रतीयमाना एव आत्मा न तु आत्मा ज्ञानस्वरूपः स च ज्ञानादीनां चतुर्दशगुणानाम् आश्रयः ज्ञानेच्छाकृत्यदृष्टभोगानां सामानाधिकरण्येन प्रतीतेः आत्मा भोक्तैव न तु कर्तेति इत्यपि न समीचीनम् अन्यः करोति फलमन्यो भुङ्क्ते इति सर्वदर्शनविरुद्धत्वात् स च विभुः अणुत्वे सर्वाङ्गीणसुखाद्यनुपलब्धिप्रसङ्गात् मध्यमपरिमाणत्वे यन्मध्यमपरिमाणं तदनित्यमिति व्याप्य अनित्यत्वापत्तेः अतः विभुरेव आत्मा नित्यश्च वीतरागजन्मादर्शनादिति सूत्रेण तस्य अनादित्वस्य साधितत्वेन अनादेर्भावस्य नाशासम्भवात् अतः आत्मा न्यायवैशेषिकमते आत्मा देहाद्यतिरिक्तः ज्ञानादिभिन्नः ज्ञानाद्याश्रयः नित्यो विभुरिति सिद्धम् इत्युक्त्वा अत्र विरम्यते मया नमस्ते